सर्वेभ्यो नमो नमः। संस्कृत सन्निधानम् इति यूट्यूब पटले भवतां सर्वेषां स्वागतं करोमि। अद्य अस्यां कक्षायाम् अस्माकं चर्चायाः विषयः अस्ति शिक्षायाः परिचयः। गतकक्षायां शिक्षा, विद्या, ज्ञानम् इति एतेषां शब्दानां सामान्य परिचयः अस्माभिः सम्प्राप्तः। अद्य वयम् एतैः शब्दैः सह सम्बद्धानां केषाञ्चन पद्यानां कासाञ्चन सूक्तीनां च परिचयं प्राप्नुमः। अस्माकं शास्त्रं वदति ज्ञानात् ऋतेन मुक्तिः, अर्थात ज्ञानं विना मुक्तिः नास्ति। ज्ञान प्राप्तेः समनन्तरमेव मुक्तिः जायते। ज्ञान प्राप्तिः, मोक्ष प्राप्तिः, ईश्वर भक्तेः, धार्मिक भावनायाश्च विकासः, आध्यात्मिकतायाः विकासः, एतादृशानि अस्माकं पारम्परिकाणि उद्देश्यानि अपि निर्दिष्टानि वर्तन्ते। अतः एवं प्रकारेण वयं सर्वादौ ज्ञानं प्राप्नुमः। ज्ञान प्राप्तेः अनन्तरमेव मोक्षः, मुक्तिः सम्भवति इति शास्त्राणाम् अभिप्रायः। पुनश्च ज्ञानं तृतीयं मनुजस्य नेत्रम्, अर्थात ज्ञानं मनुष्यस्य तृतीयं नेत्रमस्ति। ज्ञानरूपकेण तृतीय नेत्रेण मनुष्यः सर्वं किमपि तत्त्वं ज्ञातुं समर्थः भवति। चर्मचक्षुभ्यां मनुष्यः केवलं सांसारिक वस्तूनां, भौतिक वस्तूनां दर्शनं करोति, परन्तु यदा तस्य तृतीयं नेत्रम् आविर्भूतं भवति, कीदृशं तृतीयं नेत्रं? ज्ञानरूपकं तृतीय नेत्रं यदा तस्य उदेति, तदानीं सः अस्य संसारस्य सर्वाणि तत्त्वानि ज्ञातुं प्रभवति। तस्मात् शास्त्रं वदति ज्ञानं तृतीयं मनुजस्य नेत्रं समस्ततत्त्वार्थविलोकिदक्षम् इति। पुनश्च उच्यते न हि ज्ञानेन सदृशं पवित्रमिह विद्यते, अर्थात अस्मिन् संसारे ज्ञानमेव पवित्रं वस्तु किमपि नास्ति। ज्ञानमेव सर्वोत्कृष्टं पवित्रं वस्तु अस्ति। ज्ञानमेव सर्वान् जनान् पवित्रीकरोति। ज्ञानमाध्यमेन ज्ञानं सम्प्राप्य जनाः पवित्रान्तःकरणाः भवन्तीति। तथैव उच्यते ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा, अर्थात यदा ज्ञानाग्निः प्रज्वलितः भवति तदानीं मानवानां यानि अनैतिककर्माणि भवन्ति, सर्वाणि अनैतिककर्माणि भस्मीभूतानि जायन्ते। सर्वाणि पापकर्माणि भस्मीभूतानि भवन्ति। मनुष्यः शुद्धः भवति, पवित्रः भवति। पुनश्च अस्माकं शास्त्रं वदति, किं वदति? येषां न विद्या न तपो न दानं, ज्ञानं न शीलं न गुणो न धर्मः, ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति। ते मर्त्यलोके भुवि भारभूतः मनुष्यरूपेण मृगाश्चरन्ति। ते मर्त्यलोके, ते नाम ते जनः मर्त्यलोके अस्मिन् संसारे भारभूतः सन्तः, अस्य संसारस्य भारसदृशाः सन्तः केवलम् इतस्ततः भ्रमणं कुर्वन्ति, इतस्ततः विचरन्ति। कथं?
पशुवत् विचरन्ति। तेषां स्वरूपं तु मनुष्य स्वरूपं भवति, तेषां शरीरं तु मानव शरीरं भवति, परन्तु ते केवलं पशुवत् एव इतस्ततः अटन्ति, विचरन्ति, भ्रमणं कुर्वन्ति। तर्हि के ते जनाः? येषां न विद्या न तपः न दानं न ज्ञानं न शीलं न गुणः न कश्चन धर्मः। अर्थात येषु जनेषु ज्ञानं तपः धर्मः दानं ज्ञानम् इत्यते गुणाः न भवन्ति, ते केवलम् अस्मिन् संसारे भारभूताः सन्तः इतस्ततः विचरणं कुर्वन्ति। अस्मिन् संसारे तेषां किमपि दायित्वं नास्ति, समाजं प्रति राष्ट्रं प्रति तेषां किमपि कर्तव्यं नास्ति। ते केवलं वृथा विवादेन वृथा कलहेन निद्रया विलास व्यसनेन इतस्ततः भ्रमणेन एव कालं यापयन्ति। वास्तविकरूपेण ते अशिक्षिताः एव सन्ति इति अस्य श्लोकस्य तात्पर्यम्। पुनश्च वयम् अन्यतेकं पद्यं जानीमः। अपूर्वः कोऽपि कोशोऽयं विद्यते तव भारते, व्ययतो वृद्धिमायाति क्षयमायाति संचयात्। अत्र कश्चन छात्रः कश्चन उपासकः भगवतीं सरस्वतीं मातरं स्तौति। सः वदति, भो मातः, भवत्याः एतादृशः कश्चन अपूर्वः कोशागारः वर्तते। कोशागारः नाम बैंक। बैंक इति वयं जानीमः। जनाः प्रायः प्रतिदिनं गच्छन्ति, तत्र धनानि स्थापयन्ति। धनानां स्थापनेन धनानां वृद्धिः भवति तत्र। पुनः ते तेषाम् आवश्यकतानुसारं धनानि ततः निष्कासयन्ति। तेषां धनानां स्वकार्येषु उपयोगं कुर्वन्ति। तथैव भगवत्याः सरस्वत्याः अपि एकः कोशागारः अस्ति। यस्मिन् कोशागारे यदि वयं तत्र धनानि व्ययीकुर्मः तर्हि तानि धनानि वर्धितानि भवन्ति। यथोक्तं व्ययतो वृद्धिमायाति। तथैव वयं तत्र गत्वा यदि धनानां सञ्चयं कुर्मः तर्हि तानि धनानि नष्टानि भवन्ति। यथोक्तं क्षयमायाति संचयात्। अर्थात भगवत्याः सरस्वत्याः कोशागारे यदि वयं धनानि व्ययीकुर्मः तर्हि तानि धनानि वर्धितानि भवन्ति। यदि वयं धनानि सञ्चयामः तानि धनानि नष्टानि भवन्ति। एतादृशं महत् धनं भगवत्याः सरस्वत्याः कोशे वर्तते। तर्हि किं तद्धनं जानन्ति वा? आम्, विद्याधनम्। उच्यते विद्याधनं सर्वधनं प्रधानम्। पुनश्च वयमत्र अन्यतपि एकं पद्यं जानीमः। विद्या ददाति विनयं विनयात् याति पात्रतां, पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। एतत् एकं प्रसिद्धं पद्यं वर्तते। प्रायः सर्वे परिचिताः स्युः। विद्या ददाति विनयं विनयात् याति पात्रतां, पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्या विनयं ददाति, विनयात् अस्मासु पात्रता आगच्छति, पात्रत्वात् वयं धनं प्राप्नुमः, धनात्
धर्मं ततः सुखं प्राप्नुमः इति। विद्या ददाति विनयं विद्यामर्जयित्वा ज्ञानं संप्राप्य वयं विनय संपन्नाः भविष्यामः। अस्मासु विनयगुणाः आगच्छन्ति। अस्मासु यदा विनयगुणानां समावेशः जायते तदानीं वयं योग्याः भविष्यामः। अस्मासु पात्रता आगच्छति। वयं क्षमता संपन्नाः भविष्यामः। कुत्र क्षमता? धनार्जनं कर्तुम् अस्मासु क्षमता आगच्छति। पात्रत्वात् धनमाप्नोति। अस्मासु क्षमता भवति, योग्यता भवति चेत् वयं धनार्जनं कर्तुं सन्नद्धाः भविष्यामः। धनं जगतः मूलं वर्तते। धनं सर्वाणि सौकर्याणि अस्माकं कृते प्रयच्छति। बिना धनं किमपि न संभवति। यस्य पार्श्वे धनं नास्ति सः अस्मिन् संसारे निन्दितः भवति। तं जनं न कोऽपि प्रशंसति। धनम् अत्यन्तम् आवश्यकम् अस्माकं कृते। तर्हि धनं कथम् आगच्छति? पात्रत्वात् धनम् आगच्छति। धनात् धर्मं। प्रायः धर्मकार्यं कर्तुं सर्वे वाञ्छन्ति। शास्त्रमपि वदति धर्माचरणं कुरु। यदि अस्माकं पार्श्वे धनानि न भवन्ति वयं धर्मकार्यम् आचरितुं समर्थाः न भविष्यामः। एतदर्थं धनम् अत्यन्तम् आवश्यकं भवति। धनेन विना वयं किमपि साधयितुं न शक्नुमः। तद्धनं कथम् आगच्छति? पात्रत्वात् आगच्छति। धर्मार्जनं कर्तुं वयं कथं प्रभवामः? यदा अस्माकं पार्श्वे धनानि भवन्ति तदानीमेव वयं धर्मार्जनं कर्तुं समर्थाः भविष्यामः। धर्म इति शब्दस्य बहूनि लक्षणानि, अनेके अर्थाः अस्माकं शास्त्रेषु वर्तन्ते। धर्मस्य 10 लक्षणानि वर्तन्ते। पुनश्च अस्माकं सर्वेषां विविधासु परिस्थितिषु विविधाः धर्माः वर्तन्ते। यथा राज्ञः धर्मः, अध्यापकानां धर्मः, छात्राणां धर्मः, पितॄणां धर्मः, मातॄणां धर्मः, सामाजिकानां धर्मः, नागरिकाणां धर्मः। एवं प्रकारेण भिन्न भिन्न परिस्थितिषु धर्माणां स्वरूपमपि भिन्नं भिन्नं भवति। अस्माभिः अस्माकं धर्मः परिपालनीयः भवति। यदि अस्माकं पार्श्वे धनं नास्ति तर्हि वयं धर्मकार्यं सम्पादयितुं न शक्नुमः। अस्माकम् उत्तरदायित्वं सम्पादयितुं असमर्थः भविष्यामः। पुनश्च उच्यते ततः सुखम्। कुतः सुखम्? यदि वयं धर्माचरणं कुर्मः, अस्माकं कर्तव्यानि उत्तरदायित्वानि समये एव परिपालयामः, तदानीमेव वयं सुखिनः भविष्यामः। अन्यथा किं? व्यसनेन च मूर्खाणां निद्रया कलहेन वा इति एवं प्रकारेण अस्माकं जीवनं गच्छति। अत्र वयं जानीमः विद्याद्वारा विनयगुणः आगच्छति। विनयगुणात् वयं सत्पात्ररूपेण अस्माकं दक्षताम्, अस्माकं क्षमताम्, अस्माकं योग्यतां परिप्रकाशयामः। योग्यतायाः आगमनात् परं वयं धनार्जनं कर्तुं सन्नद्धाः भविष्यामः। यदा वयं धनार्जनं कर्तुं समर्थाः भवामः तदानीं धर्माचरणं कर्तुं प्रभवामः। यदा धर्माचरणं समयानुसारं वयं कुर्मः, अस्माकं धर्मं परिपालयामः, तदानीमेव वयं सुखं प्राप्नुमः इति अस्य पद्यस्य तात्पर्यम्। तर्हि एवं प्रकारेण
विद्यायाः शिक्षायाः ज्ञानस्य महिमा अस्माकं शास्त्रेषु प्रकीर्तितः वर्तते। अद्य अस्यां कक्षायाम् अस्माकम् एतादृशः विचारः पुनः वयम् अग्रिमकक्षायाम् अत्रैव यूट्यूब पटले पुनः उपस्थितः भविष्यामः। तावत्पर्यन्तं भवद्भ्यः सर्वेभ्यः धन्यवादं समर्पयामि। नमो नमः।